नमस्ते महाराष्ट्र चैनल मध्ये सर्वेषां स्वागतम। साप्ताहिक वार्ता श्रूयन्तां। प्रवाचकः निखिल बडवे। मुख्य वार्ता। आषाढी एकादश्याः कृते संत तुकाराम महाराजस्य पालखी देहूतः पंढरपुरे प्रस्थानं कृतवती। तथा च संत ज्ञानेश्वर महाराजस्य पालखी अपि आलन्दीतः प्रस्थानं कृतवती। प्रधानमंत्री नरेंद्र मोदी एतस्मिन् रविवासरे आकाशवाण्या मन की बात इति कार्यक्रमे अस्य मासस्यतः देशवासिभिः स्वविचारं विनिमयं करिष्यति। केंद्रीय अन्वेषण विकारेण नीट यूजीसी परीक्षा संबंधे द्वौ जनौ निगृहीतौ। प्रशासनपक्षतः भाजपा सदस्य ओम बिर्ला लोकसभाया नाथरूपेण चितः। गतलोकसभायाः अध्यक्षः अपि सः एव आसीत्। लोकसभायाः अधिवेशनस्य प्रथमदिने 22 सदस्याः संस्कृतेन शपथं स्वीकृतवन्तौ। महाराष्ट्रराज्ये विधानसभायाः प्राकृतसत्रस्य प्रथमदिने विपदिदलेन ऋणक्षमा प्राकृतिक आपदाभिः प्रभावितानां कृषकाणां समस्यानां विषये विरोधं प्रदर्शनं कृतः। इदानीं सोलापुर जनपदस्य वार्ता। शिक्षणस्य मूलाधारे आयुष्ये यश प्राप्नोति इति पुण्यश्लोक अहिल्यादेवी होळकर विद्यापीठस्य कुलगुरुः डॉक्टर प्रकाश महानवर उक्तवान्। निमित्तम् आसीत् अंत्रोळीकर नगरस्य श्री चैतन्य टेक्नो विद्यालयस्य उद्घाटनम्। पंढरपुर नगरे मुख्यमंत्री महोदय कृते आषाढी एकादश्याः शासकीय पूजार्थम् आमन्त्रणं दत्तवान्। राष्ट्रीय स्वयंसेवक संघस्य सरसंघचालक डॉक्टर मोहन भागवत महोदयः सोलापुर जनपदे आगतवान्। अक्कलकोट नगरे तत्र स्वामी समर्थ दर्शनार्थ अनन्तरं प्रभावितः अभवत् इति प्रदर्शितवान्। सः अक्कलकोट नगरे वटवृक्ष मंदिरे, समाधि मंदिरे तथा अन्नछत्रमण्डले गतवान्। तथा सोलापुर नगरे अपि सिद्धेश्वर मंदिरे दर्शनम् अकरोत्। तथा सोलापुर नगरे सिद्धेश्वर मंदिरस्य दर्शनम् अकरोत्। सोलापुर जनपदे सर्वत्र राजश्री शाहू महाराजस्य जन्मवार्षिकम् उत्साहे सम्पन्नः। हरिवै देवकरण प्रशालायाः मध्ये अपि राजश्री शाहू महाराजस्य जन्मवार्षिकं कार्यक्रमे दयानंद महाविद्यालयस्य प्रमुखा डॉक्टर लता बामणे महोदयाः उपस्थिताः आसन्। अंगोला स्थित क्रीडा संकुलस्य कृते 3 कोटिरूप्यकाणि अनुमति प्राप्ताः। सोलापुर शहर तथा जनपदस्य मंदिरे मंगलवासरे अंगारिका चतुर्थ्याः गणेश मंदिरे सर्वत्र दर्शनार्थं भक्तगणानां संदर्भः आसन्। अभियांत्रिकी महाविद्यालयस्य प्रारंभः 1 जुलैतः तथा एकादश्या कक्षायाः प्रारंभः 15 जुलै भविष्यति। बसस्थानस्य पासः सोलापुर जनपदे सर्वत्र प्रशालायाः तः महाविद्यालयस्य छात्रैः वितरितः। लघुटङ्कलेखन परीक्षा तांत्रिक दोष परिहारार्थम् अभवत्। जनपदतः अनेका छात्राः परीक्षार्थम् आगतवन्तौ। पोलिस दलस्य लेखन परीक्षाः 7 जुलै भविष्यति। एतत् परीक्षा केवलं सोलापुर शहरस्य कृते अस्ति। जनपदे अनन्तरं भविष्यति। राष्ट्रीय कीर्तनकार चारुदत्त अफळे महोदयैः प्राचार्य शिवाजीराव भोसले स्मृति सम्मानः घोषितः। संस्कृत भारती पश्चिम महाराष्ट्र प्रान्तस्य आयोजिते संस्कृत सरल परीक्षायाः फेब्रुवारी 2024 दिनाङ्के अभवत्। हरिवै देवकरण प्रशालायाः परीक्षा सम्पन्नः। शनिवासरे परीक्षायाः प्रमाणपत्राणि वितरितानि। परीक्षायाः मध्ये 27 छात्रैः 100 गुणाङ्कः प्राप्तवान्। परीक्षायाः परिणामः 100% आगतवान्। बहु उत्साहः आसीत्। इदानीं क्रीडावृत्तः। 2020 विश्वचषक स्पर्धायाः अन्तिमचरणे भारतयः
जय प्राप्तवान्। अन्य महिला कन्दुकक्रीडामध्ये भारतदेशः 600 धावनसङ्ख्याः कृतवान्। अन्ते तापमानः कमालतापमानः 34° तथा किमान तापमान 23° इति वार्ताः। अग्रिमसप्ताहे मिलामः। धन्यवादः।